चतुर्भजचतुर्वरः आह स्तुहिष्वर्गर्तदसंयुवानं मृगण्णभीमोपहत्रमुग्रं मृडाचरित्रे क्रुद्रस्तवानो अन्यन्ते अस्मन्निवबन्धसेनाः परिणो रुद्रस्य हेत्रविरक्तवरतेशेषद्रमद्रकायोः अवस्थिरा भगवद्भस्तनुष्टमेन्वस्तोकाय प्रणयागमणयाभीष्टमशवदमशवोन सुमना भवा परमे वृक्षायुधनिधाय कृत्यमसनाशविनाकं विप्रदाभिः विकृस्ते सहस्रकं हेतयोन्यमस्मिन्नुपद्युताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराजेन मुकामुजे सहस्राणि सहस्रशो ये रुद्रा अधभूम्याहं तेषाकं सहस्रो जने वधन्वान्तमसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिविजे शामन्नं वातो वृषमशमस्ते दश प्राचे दश दक्षिणा दश प्रदेशे दशोधि दशोर्ध्वास्तेभ्यो नमस्ते नो पुणेदयं दुष्मयश्चनो द्वेषतं भोजं भेदधामि त्र्यम्बकददामहे सुगन्धिं पुष्टवर्धनं कुर्वारुकमिव बन्धनान् मृत्योर्मुक्षीय महामृताः यो रुद्रो अग्नो यो अप्सुजवोषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमष्टु सुशेषतन्वा यो विश्वस्य केतवे यक्ष्वाः महेशो मनसाय रुद्रं नमो देवमसुरन्ध्वस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोजं शिवाभिमर्शनः एते सहस्रमेवाशामृत्योमर्त्याय हन्तवेतान् यज्ञस्य भजया सर्वान् विददामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानान् ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाः व्याजस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो। अग्ना विष्णु सदोषसे वावर्धन्तु वाङ्गिरः गृह्णेर्वाजे विरागतं वाजष्टमे प्रसवष्टमे प्रीतिष्टमे प्रसरिष्टमे धीतिष्टमे क्रतुष्टमे स्वरष्टमे श्लोकष्टमे श्रावष्टमे श्रुतिष्टमे ज्योतिष्टमे सुभष्टमे प्राणष्टमे पानष्टमे व्यानष्टमे सुष्टमे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुष्ट मे श्रोत्रञ्च मे दक्षिष्ट मे बलञ्च मे भोजश्च मे सहष्ट मे आजुष्ट मे जरा च मे आत्मा च मे तनोष्ट मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे मनोगंश च मे शरीराणि च मे ज्येष्ठं च मे आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे परिमा च मे प्रथिमा च मे वर्ष्मा च मे द्राभुजा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे धृष्ट मे एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च मे समश्च विजश्च क्रतश्च सुमश्च मूर्धा च विष्णुयश्चान्त्याजनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवः मनुर्यग्ने बृहस्पतिर्।